श्री गणपति अथर्वशीर्ष। ओम नमस्ते गणपतये। तमे प्रत्यक्षं तत्त्वमसि, तमे केवलं कर्तासि, तमे केवलं धर्तासि, तमे केवलं हर्तासि, तमे सर्वं खल्विदं ब्रह्मासि, तं साक्षादात्मासि नित्यं ऋत्वं वच्मि सत्यं वच्मि औतं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यम् अपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोद्धर्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समं तात्। तं वाङ्मयस्तं चिन्मयः तं आनन्दमयस्तं ब्रह्मयः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं ततो जायते, सर्वं जगदिदं ततस्तिष्ठति, सर्वं जगदिदं तैलमेष्यति, सर्वं जगदिदं तै प्रत्येति। तं भूमिरापोऽनलो नीनो नभः तं चत्वारि वाक्पदानि, तं गुणत्रयातीतः तं कालत्रयातीतः तं देहत्रयातीतः तं मूलाधारस्तोऽसि नित्यं तं शक्तित्रयात्मकः तं योगिनो ध्यान्ति नित्यं। तं ब्रह्मा तं विष्णु स्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं। ककारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारच्छान्तरूपं बिन्दुरुत्तरूपं। नादः सन्धानं सहिता सन्धि शेषा गणेश विद्या गणक ऋषि निर्षद गायत्री छन्दः गणपतिर्देवता। ओम गंग गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमं लम्बोदरं शुभ्रकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकपिनं देवं जगत्कारणमुच्यतम्। आविर्भूत च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्याति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमो ते अस्तु लंबोदराय एकदंताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। ओम गं गणपते नमः। ओम गं गणपते नमः। ओम गं गणपते नमः। श्री गणपति अथर्वशीर्ष। ओम नमस्ते गणपतये। तमे प्रत्यक्षं तत्त्वमसि, तमे केवलं कर्तासि, तमे केवलं धर्तासि, तमे केवलं हर्तासि, तमे सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋत्वं वच्मि सत्यं वच्मि औतं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यम् अपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोद्धर्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समं तात्। तं वाङ्मयस्तं चिन्मयः तं आनन्दमयस्तं ब्रह्मयः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं ततो जायते, सर्वं जगदिदं ततस्तिष्ठति, सर्वं जगदिदं तैलमेष्यति, सर्वं जगदिदं तै प्रत्येति। तं भूमिरापोऽनलो नीनो नभः तं चत्वारि वाक्पदानि, तं गुणत्रयातीतः तं कालत्रयातीतः तं देहत्रयातीतः तं मूलाधारस्तोऽसि नित्यं तं शक्तित्रयात्मकः तं योगिनो ध्यान्ति नित्यं। तं ब्रह्मा तं विष्णु स्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं। ककारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारच्छान्तरूपं
बिन्दुरुत्तरूपं नादः सन्धानं सहिता सन्धि शेषा गणेशविद्या गणक ऋषि निर्जद गायत्री छन्दः गणपतिर्देवता ॐ गंग गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीम् अभ्यं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकपिनं देवं जगत्कारणमुच्चतम् आविर्भूत च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्याति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमो ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ गं गणपते नमः। ॐ गं गणपते नमः। ॐ गं गणपते नमः। श्री गणपति अथर्वशीर्ष। ओम नमस्ते गणपतये तमे प्रत्यक्षं तत्त्वमसि तमे केवलं कर्तासि तमे केवलं धर्तासि तमे केवलं हर्तासि तमे सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋत्वं वच्मि सत्यं वच्मि औतं मां वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोद्धर्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समं तात्। तं वाङ्मयस्तं चिन्मयः तं आनन्दमयस्तं ब्रह्मयः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं ततस्तिष्ठति सर्वं जगदिदं तैलमेष्यति सर्वं जगदिदं तै प्रत्येति तं भूमिरापोडनलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं कालत्रयातीतः तं देहत्रयातीतः तं मूलाधारस्तोऽसि नित्यं तं शक्तित्रात्मकः तं योगिनो ध्यान्ति नित्यं तं ब्रह्मा तं विष्णु स्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारोच्छान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं सहिता सन्धि शेषा गणेशविद्या गणक ऋषि निर्जद गायत्री छन्दः गणपतिर्देवता ॐ गंग गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीम् अभ्यं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकपिनं देवं जगत्कारणमुच्चतम् आविर्भूत च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्याति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमो ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ गं गणपते नमः। ॐ गं गणपते नमः। ॐ गं गणपते नमः। श्री गणपति अथर्वशीर्ष। ॐ नमस्ते गणपतये तमे प्रत्यक्षं तत्त्वमसि तमे केवलं कर्तासि तमे केवलं धर्तासि तमे केवलं हर्तासि तमे सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋत्वं वच्मि सत्यं वच्मि औतं मां वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोद्धर्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समं तात्।
तं वाङ्मस्तं चिन्मयः तं आनन्दमस्तं ब्रह्मः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं ततस्तिष्ठति सर्वं जगदिदं तैलमेष्यति सर्वं जगदिदं तै प्रत्येति तं भूमिरापोर्णलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं कालत्रयातीतः तं देहत्रयातीतः तं मूलाधारस्तोऽसि नित्यं तं शक्तित्रात्मकः तं योगिनो ध्यान्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारोच्छान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं सहिता सन्धि शेषा गणेशविद्या गणक ऋषि निर्षद गायत्री छन्दः गणपतिर्देवता ॐ गंग गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीम् अभ्यं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकपिनं देवं जगत्कारणमुच्चतम् आविर्भूत च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्याति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमो ते अस्तु लंबोदराय एकदंताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम गं गणपते नमः ओम गं गणपते नमः ओम गं गणपते नमः। श्री गणपति अथर्वशीर्ष। ओम नमस्ते गणपतये तमे प्रत्यक्षं तत्त्वमसि तमे केवलं कर्तासि तमे केवलं धर्तासि तमे केवलं हर्तासि तमे सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं हृत्वं वच्मि सत्यं वच्मि औतं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोद्धर्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समं तात तं वाङ्मस्तं चिन्मयः तं आनन्दमस्तं ब्रह्मः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं ततस्तिष्ठति सर्वं जगदिदं तैलमेष्यति सर्वं जगदिदं तै प्रत्येति तं भूमिरापोर्णलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं कालत्रयातीतः तं देहत्रयातीतः तं मूलाधारस्तोऽसि नित्यं तं शक्तित्रात्मकः तं योगिनो ध्यान्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारोच्छान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं सहिता सन्धि शेषा गणेशविद्या गणक ऋषि निर्षद गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीम् अभ्यं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकपिनं देवं जगत्कारणमुच्चतम् आविर्भूत च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्
एवं ध्याति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमो ते अस्तु लंबोदराय एकदंताय विघ्न विनाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। ओम गं गणपते नमः। ओम गं गणपते नमः। ओम गं गणपते नमः। श्री गणपति अथर्वशीर्ष। ओम नमस्ते गणपतये तमे प्रत्यक्षं तत्त्वमसि तमे केवलं कर्तासि तमे केवलं धर्तासि तमे केवलं हर्तासि तमे सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋत्वं वच्मि सत्यं वच्मि औतं माम् वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यम् अपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोद्धर्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समं तात। तं वाङ्मयस्तं चिन्मयः तं आनन्दमयस्तं ब्रह्मयः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं ततस्तिष्ठति सर्वं जगदिदं तैलमेष्यति सर्वं जगदिदं तै प्रत्येति तं भूमिरापोडनलो नीनो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं कालत्रयातीतः तं देहत्रयातीतः तं मूलाधारस्तोऽसि नित्यं तं शक्तित्रयात्मकः तं योगिनो ध्यान्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारच्छान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धि शेषा गणेशविद्या गणक ऋषि निर्जद गायत्री छन्दः गणपतिर्देवता। ओम गंग गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमं लम्बोदरं शुभ्रकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकपिनं देवं जगत्कारणमुच्यतम् आविर्भूत च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्याति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमो ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। ओम गं गणपते नमः। ओम गं गणपते नमः। ओम गं गणपते नमः। श्री गणपति अथर्वशीर्ष। ओम नमस्ते गणपतये तमे प्रत्यक्षं तत्त्वमसि तमे केवलं कर्तासि तमे केवलं धर्तासि तमे केवलं हर्तासि तमे सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋत्वं वच्मि सत्यं वच्मि औतं माम् वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यम् अपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोद्धर्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समं तात। तं वाङ्मयस्तं चिन्मयः तं आनन्दमयस्तं ब्रह्मयः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं ततस्तिष्ठति सर्वं जगदिदं तैलमेष्यति सर्वं जगदिदं तै प्रत्येति तं भूमिरापोडनलो नीनो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं कालत्रयातीतः तं देहत्रयातीतः तं मूलाधारस्तोऽसि नित्यं तं शक्तित्रयात्मकः तं योगिनो ध्यान्ति नित्यं तं ब्रह्मा
तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारोच्छान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धि शेषा गणेशविद्या गणक ऋषि निर्जद गायत्री छन्दः गणपतिर्देवता ॐ गंग गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीम् अभ्यं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमं लम्बोदरं शुभ्रकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकपिनं देवं जगत्कारणमुच्चतम् आविर्भूत च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्याति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमो ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवस्तुताय श्रीवरदमूर्तये नमो नमः। ॐ गं गणपते नमः। ॐ गं गणपते नमः। ॐ गं गणपते नमः। श्री गणपति अथर्वशीर्ष। ॐ नमस्ते गणपतये तमे प्रत्यक्षं तत्त्वमसि तमे केवलं कर्तासि तमे केवलं धर्तासि तमे केवलं हर्तासि तमे सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋत्वं वच्मि सत्यं वच्मि औतं माम् वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोद्धर्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समं तात् तं वाङ्मयस्तं चिन्मयः तं आनन्दमस्तं ब्रह्मयः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं ततस्तिष्ठति सर्वं जगदिदं तैलमेष्यति सर्वं जगदिदं तै प्रत्येति तं भूमिरापोडनलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं कालत्रयातीतः तं देहत्रयातीतः तं मूलाधारस्तोऽसि नित्यं तं शक्तित्रयात्मकः तं योगिनो ध्यान्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारोच्छान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धि शेषा गणेशविद्या गणक ऋषि निर्जद गायत्री छन्दः गणपतिर्देवता ॐ गंग गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीम् अभ्यं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमं लम्बोदरं शुभ्रकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकपिनं देवं जगत्कारणमुच्चतम् आविर्भूत च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्याति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमो ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवस्तुताय श्रीवरदमूर्तये नमो नमः। ॐ गं गणपते नमः। ॐ गं गणपते नमः। ॐ गं गणपते नमः। श्री गणपति अथर्वशीर्ष। ॐ नमस्ते गणपतये तमे प्रत्यक्षं तत्त्वमसि तमे केवलं कर्तासि तमे केवलं धर्तासि तमे केवलं हर्तासि तमे सर्वं खल्विदं ब्रह्मासि
तं साक्षादात्मासि नित्यं ऋत्वं वच्मि सत्यं वच्मि औतं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोद्धर्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समं तात् तं वाङ्मयस्तं चिन्मयः तं आनन्दमयस्तं ब्रह्मयः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं ततः सृष्टति सर्वं जगदिदं तैलमेष्यति सर्वं जगदिदं तै प्रत्येति तं भूमिरापोडनलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं कालत्रयातीतः तं देहत्रयातीतः तं मूलाधारस्तोऽसि नित्यं तं शक्तित्रयात्मकः तं योगिनो ध्यान्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारच्छान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं सहिता सन्धि शेषा गणेश विद्या गणक ऋषि निर्जद गायत्री छन्दः गणपतिर्देवता ॐ गंग गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीम् अभ्यं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकपिनं देवं जगत्कारणमुच्चतम् आविर्भूत च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्याति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमो ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ गं गणपते नमः ॐ गं गणपते नमः ॐ गं गणपते नमः श्री गणपति अथर्वशीर्ष ओम नमस्ते गणपतये तमे प्रत्यक्षं तत्त्वमसि तमे केवलं कर्तासि तमे केवलं धर्तासि तमे केवलं हर्तासि तमे सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋत्वं वच्मि सत्यं वच्मि औतं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोद्धर्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समं तात् तं वाङ्मयस्तं चिन्मयः तं आनन्दमयस्तं ब्रह्मयः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं ततः सृष्टति सर्वं जगदिदं तैलमेष्यति सर्वं जगदिदं तै प्रत्येति तं भूमिरापोडनलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं कालत्रयातीतः तं देहत्रयातीतः तं मूलाधारस्तोऽसि नित्यं तं शक्तित्रयात्मकः तं योगिनो ध्यान्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारच्छान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं सहिता सन्धि शेषा गणेश विद्या गणक ऋषि निर्जद गायत्री छन्दः गणपतिर्देवता ॐ गंग गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि
तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीम् अभ्यं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमं लम्बोदरं शुभ्रकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकपिनं देवं जगत्कारणमुच्चतम् आविर्भूत च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्याति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये, नमो प्रमथपतये, नमो ते अस्तु लंबोदराय एकदंताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। ओम गं गणपते नमः, ओम गं गणपते नमः, ओम गं गणपते नमः। श्री गणपति अथर्वशीर्ष। ओम नमस्ते गणपतये, तमे प्रत्यक्षं तत्त्वमसि, तमे केवलं कर्तासि, तमे केवलं धर्तासि, तमे केवलं हर्तासि, तमे सर्वं खल्विदं ब्रह्मासि, तं साक्षादात्मासि नित्यं ऋत्वं वच्मि सत्यं वच्मि औतं माम् वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यम् अपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोद्धर्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समं तात्। तं पाङ्मस्तं चिन्मयः तं आनन्दमस्तं ब्रह्मः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं ततः सृष्टति सर्वं जगदिदं तैलमेष्यति सर्वं जगदिदं तै प्रत्येति तं भूमिरापोडनलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं कालत्रयातीतः तं देहत्रयातीतः तं मूलाधारतोऽसि नित्यं तं शक्तित्रयात्मकः तं योगिनो ध्यान्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारच्छान्तरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धि शेषा गणेश विद्या गणक ऋषि निर्षद गायत्री छन्दः गणपतिर्देवता। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीम् अभ्यं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमं लम्बोदरं शुभ्रकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकपिनं देवं जगत्कारणमुच्चतम् आविर्भूत च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्याति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये, नमो प्रमथपतये, नमो ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। ओम गं गणपते नमः, ओम गं गणपते नमः, ओम गं गणपते नमः। और आप सभी मेरी YouTube चैनल ज्ञान धारा को लाइक, शेयर और सब्सक्राइब करना ना भूलें।